ध्यानम् उत्तप्तहेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुश्शरयुताङ्कुशपाशशूलां रम्भैर्भुजैश्च तदतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि दितेन्दुलेखाम् ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच निशुम्भं नियतं दृष्ट्वा भ्रातरं प्राणसंविदां हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलाबले पादुष्टे त्वं मा दुर्गे कर्मभावः अन्यासां बलमाश्रित्य युध्यसे याति मानिनी देव्योवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्यैदा दुष्टमय्येव विशन्तो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयां तस्य देव्यास्तसौ जग्मुरेकैवासीत् तदाम्बिका देव्योवाच अहं विभूत्या बहुवीर्यरूपैर्यदस्थिता तत्समृतं मयैकैव तिष्ठम्याजौ स्थिरो भव ऋषिरोवाच ततः प्रभविते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणां सरवर्षैषितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमवद्भूय सर्वलोकभयङ्करां दिव्यान्यस्त्राणि शतशो मुमुजे यान्यथाम्बिका भवञ्जातानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भवञ्जालिलयोग्रहुङ्कारोच्चारणादिभिः ततः शरशतैर्देवी माच्छादायतशोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवि चक्रेण तामप्यस्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुवत् अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः तस्यापतदैवासु खड्गां चिच्छेदचण्डिका धनुर्मुक्तैः बाणैः चर्मचार्ककरामलां हता स्वसददा दैत्यच्छिन्नधन्नाभिशारथिः जग्राहमुद्गरं घोरम् अम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयात् तलप्रहारविहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव ततोत्थितः उत्पत्य च प्रगिर्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युधेतेन चण्डिका नियुद्धं खेतदा दैत्यश्चण्डिका च परस्परं चक्रतो प्रथमं सिद्धा मुनिविस्मयकारकां ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरम् जगत्यां पातयामास भित्त्वा शूलेन वक्षसि शकतासुपपातोर्भ्यां देवी शूलाग्रवीक्षतः चालयान् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थमतीवाप निर्बलं च भवन्नवः उत्पातमेघा शुल्काये प्रागा संस्थे समं ययोः सरितो मार्गवाहिन्यस्तथा संस्त्रत्रपातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्नियते तस्मिन् गन्धर्वा ललितं जगोः अवादयस्तथैवान्येन नितुप्साप्सरो गणाः बभो पुण्यस्तथा वाता सुप्रभो बुद्धिवाकरः जज्जलुश्चाग्नयः शान्ता शान्ता दिग्जनितस्वनाः ॐ जगदम्बार्पणमस्तु ध्यानं बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीं ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरावन्यपुरोगमास्तां कात्यायनीं तुष्टुपुरिष्टलाभाद्विकाशिवक्त्राब्जविकाशिताशाः देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य
आधारभूता जगतस्त्वमेका महीस्वरूपेण जगतस्थितासि अपां स्वरूपस्थितया त्वयैतदाप्यायते कृष्णमलङ्गवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्तं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि वेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्काते स्तुतिस्तव्यपरा परोक्तिः सर्वभूत यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतयैका वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौसाम्बाक्षरिके देवी नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटभृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदासार्ङ्गगृहीतपरमायुधे प्रसीद वैष्णवीरूपे नारायणि नमोऽस्तुते गृहीतोग्रमाचक्रे दष्टोद्धितवसुन्धरे वराहरूपिणी शिवे नारायणि नमोऽस्तुते निसिंहरूपेणोग्रेण हन्तुं दैत्यान् गतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणि नमोऽस्तुते शिवदूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते द्रष्टाकरालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मी लज्जे महाविद्ये सद्ये पुष्टिस्वदे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते मेधे सरस्वती वरे भूति वा ब्रवीतामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भये व्यस्त्रायिनो देवी दुर्गे देवी नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितां पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरशोधनां त्रिशूलं पातु नो भीतिर्भद्रकाली नमोऽस्तुते हिनस्थिदैत्यतेजांसि स्वनेनापूर्यया जगात् सा घण्टा पातु नो देवी पापेभ्यो न सुतानि वा असुरासृक्वचापङ्का चतिदस्ते करोज्जलः शुभाय खड्गो भवतु चण्डिकेतां नतावयां रोगानशेषानपहंसि तुष्टारुष्टातु कामान् सकलानवेष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति एतत्कृतं यत्कदनत्वयाद्या धर्मद्विषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु जगात्वदन्या मम त्वकर्तेति महान्धकारे बिभ्रामयत्येतदतीव विश्वां रक्षांसि यत्रोग्रभिशासनाघा यत्रारयोधस्य बलानि यत्र दावानलो यत्र तदाब्धिमध्ये तत्र स्थिता त्वं परिभाषि विश्वां विश्वेश्वरी तं परिभाषि विश्वं विश्वात्मिका धारयसीति विश्वां विश्वेशवन्द्या भवति भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नोरिभीतेर्नित्यं यथा सुरपदोदधुनैव सद्यः पापानि सर्वजगतां प्रशमं न यासोत्पातपाकजनिताः समहोपसर्गान् प्रणतानां प्रसीदत्वं देवी विस्वार्तिहारिणी त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्योवाच वरदाहं सुरगणा परं यन्मनसेत्सदा तं वृणुद्धं प्रयच्छामि जगतामुपकारकां देवा ऊचुः सर्वबाधाप्रशमनं त्रैलोक्यस्यखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनां देव्योवाच
वैवस्वतेन्तरे प्राप्ते 28मे युगे शुम्भो निशुम्भस्यैवान्यादुत्पत्स्यते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षन्ताश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडीमी कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयः स शतवार्षिक्यामनावृष्ट्यामनम्भसे मुनिभिः संस्तुता भूमौ सम्भविष्याम्यो निजा ततः शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेव समुद्भवैः वरिष्यामि सुरा साकैरावृष्टे प्राणधारकैः साकम्भरीति विख्यातिं तदा यास्याम्यहं भुवे तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरां दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनः साहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमा देवीति विख्याता तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येयषट्पदां त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरां भ्रामरीति च मां लोकास्तदा तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्यामि ऋषंशयाम् ॐ जगदम्बार्पणम्।